श्री श्रीपद्मिनीशमरुणोज्ज्वलकान्तिमन्तं मौनीन्द्रवृन्दसुरवन्दितपादपद्मं नीरेजसम्भव मुकुन्दशिवस्वरूपं श्रीभास्करं भुवनभान्दवमाश्रयामि मार्ताण्डमीशमखिलात्मकमंशुमन्तमानन्दरूपमणिमादिकसिद्धिदञ्च आद्यन्तमद्यरहितम् च त्वाम् श्रीभास्करं नतजनाश्रयमाश्रयामि सप्ताश्वमभ्रमणिमाश्रितपारिजातम् जाम्बूनदाभमतिनिर्मलदृष्टिदं च दिव्याम्बराभरणभूषितचारुमूर्तिम् श्रीभास्करं ग्रहगणाधिपमाश्रयामि पापार्तिरोगभयदुःखहरं शरण्यं संसारगाढतमसागरतारकं च हंसात्मकम् निगमवेद्यमहस्करन् त्वाम् श्रीभास्करम् कमलबान्धवमाश्रयामि प्रत्यक्षदैवमचलात्मकमच्युतं च भक्तप्रियं सकलसाक्षिणमप्रमेयं सर्वात्मकं सकललोकहरं प्रसन्नम् श्रीभास्करं जगदधीश्वरमाश्रयामि ज्योतिस्वरूपमघसञ्चयनाशकं च तापत्रयान्तकमनन्तसुखप्रदं का च कालात्मकं ग्रहगणेन सुसेवितं च श्रीभास्करं भुवनरक्षकमाश्रयामि सृष्टिस्थितिप्रलयकारणमीश्वरं च दृष्टिप्रदं परमतुष्टिदमाश्रितानाम् इष्टार्थदं सकलकष्टनिवारकं च श्रीभास्करं मृगपतीश्वरमाश्रयामि आदित्यमार्तजनरक्षकमव्ययम् च छायाधवम् कनकरेतसमग्निगर्भम् कृपालुमखिलाश्रयमादिदेवम् लक्ष्मीनृसिंहकविपालकमाश्रयामि श्रीभास्कराष्टकमिदम् परमम् पवित्रम् यत्र श्रुतम् च पठितम् सततं स्मृतम् च तत्र स्थिराणि